पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मा स्वर्णात्मा वर्णात्मा देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मा स्वर्णात्मा वर्णात्मा देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मा स्वर्णात्मा वर्णात्मा देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मा स्वर्णात्मा वर्णात्मा देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मा स्वर्णात्मा वर्णात्मा देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मा स्वर्णात्मा वर्णात्मा देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्रस्वरूपम् उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मा स्वर्णात्मा वर्णात्मा देवं पिता माता बन्धु त्वमेव सर्वम् चन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मा स्वर्णात्मा वर्णात्मा देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मा स्वर्णात्मा वर्णात्मा देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मा सर्वात्मा वर्णात्मा देवं पिता माता बन्धु
पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्वर्णत्वं वर्णत्वं देवं पिता माता बन्धुत्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्वर्णत्वं वर्णत्वं देवं पिता माता बन्धुत्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्वर्णत्वं वर्णत्वं देवं पिता माता बन्धुत्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्रस्वरूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्वर्णत्वं वर्णत्वं देवं पिता माता बन्धुत्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं
पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्वर्णात्मं वर्णवदेवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं सर्वत्वं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्वर्णात्मं वर्णवं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्वर्णात्मं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्वर्णात्मं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्वर्णात्मं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं
पूर्णचन्द्रमुखं नीलेन्द्ररूपं नोद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मां स्वर्णात्मां वर्णात्मां देवं पितामाता बन्धुस्वजनशरणम् चन्द्रमुखं नीलेन्द्ररूपं उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मां स्वर्णात्मां वर्णात्मां देवं पितामाता बन्धुत्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपं उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मां स्वर्णात्मां वर्णात्मां देवं पितामाता बन्धुत्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपं उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मां स्वर्णात्मां वर्णात्मां देवं पितामाता बन्धुत्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपं उद्भासितं देवं दिव्यं स्वरूपं पूर्णात्मां स्वर्णात्मां वर्णात्मां देवं पितामाता बन्धुत्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपं उद्भासितं देवं दिव्यं स्वरूपं
स्वरूपम् पूर्णात्मां स्मरणात्मां वरणात्मां देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णात्मां सर्वात्मां वर्णात्मां देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णात्मां वर्णात्मां चरणात्मां देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णात्मां स्मरणात्मां वरणात्मां देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णात्मां स्मरणात्मां वरणात्मां देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णात्मां स्मरणात्मां वरणात्मां देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णात्मां स्मरणात्मां वरणात्मां देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णात्मां स्मरणात्मां वरणात्मां देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णात्मां स्मरणात्मां वरणात्मां देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णात्मां स्मरणात्मां वरणात्मां देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्र
पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्मरणत्वं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्मरणत्वं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्मरणत्वं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्मरणत्वं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रनीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्मरणत्वं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्मरणत्वं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्मरणत्वं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्मरणत्वं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्मरणत्वं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्मरणत्वं वर्णत्वं देवं पिता माता बन्धु त्वमेव सर्वम्
पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्वर्णत्वं वर्णत्वं देवं पिता माता बन्धुत्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्वर्णत्वं वर्णत्वं देवं पिता माता बन्धुत्वमेव सर्वम् पूर्णचन्द्रमुखं नीलेन्द्ररूपम् उद्भासितं देवं दिव्यं स्वरूपम् पूर्णत्वं स्वर्णत्वं वर्णत्वं देवं पिता माता बन्धुत्वमेव सर्वम् पूर्णचन्द्रमुखं